इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। 79तमे स्वातन्त्र्यदिवसावसरे प्रधानमन्त्रिणा नरेन्द्रमोदिना राष्ट्रस्य नेतृत्वं कुर्वन् आत्मनिर्भरभारतम् अङ्गीकर्तुं रक्तदुर्गस्य प्रासादात् अनेके उपक्रमाः घोषिताः। प्रधानमन्त्री उक्तवान् यत् विकसितभारतस्य दूरदृष्टिं साधयितुं सर्वकारः देशस्य भाविनागरिकाणां कल्याणाय कार्यबलस्य स्थापना करिष्यतीति। प्रधानमन्त्री मोदी पाकिस्तानाय कठोर वाक्प्रहारं कुर्वन् उक्तवान् यत् भारतं परमाणु विभीषिकां न सहतीति। ऑपरेशन सिन्दूर इत्यस्य प्रशंसाञ्च कुर्वन् अभियानमिमं सशस्त्रसेनायाः शौर्यस्य प्रबलं प्रमाणमस्तीति सः उक्तवान्। महत्वपूर्ण प्रौद्योगिकीक्षेत्रे राष्ट्रस्य शक्तिं प्रतिबिम्बयन् प्रधानमन्त्री वर्षान्तं यावत् मेड इन इंडिया सेमीकंडक्टर चिप्स इत्यस्य प्रवर्तनस्य उद्घोषणाम् अकरोत्। विदेशेषु भारतीयदूतावासैः देशभक्तिभावनया उत्साहेन च स्वातन्त्र्यदिवसाचरणं क्रियते। अपि च किश्तवाड़क्षेत्रे मेघस्फोटेन मृतानां संख्या 45 अभवत्। युद्धस्तरेण साहाय्योद्धारकार्यम् अनुवर्तते। साम्प्रतं यावत् 20,100 जनाः रक्षिताः। प्रधानमन्त्री च परिस्थितिं समीक्षितवान्। अथ वार्ताः विस्तरेण। अद्य राष्ट्रम् 79तमं स्वातन्त्र्यदिनं समाचरति। प्रधानमन्त्री नरेन्द्रमोदी देहल्याः रक्तदुर्गात् स्वातन्त्र्यदिनाचरणस्य नेतृत्वं कुर्वन् राष्ट्रध्वजम् उत्तोलितवान्। ऐतिहासिकस्य स्मारकस्य प्राकारात् राष्ट्रम् अभिसम्बोधयन् श्रीमोदी ऑपरेशन सिन्दूर इत्यस्य वीरसैनिकान् अभिवादयत्। अभियानमेतत् देशस्य सशस्त्रसेनायाः शौर्यस्य यथार्थतायाश्च प्रबलं प्रमाणमस्तीति सः उक्तवान् यत् सर्वकारः सशस्त्रसेनां मुक्तहस्तं कृत्वा रणनीतिं निश्चेतुं लक्ष्यं निर्धारयितुं समयं निर्वोढुञ्च अनुमतिं दत्तवानिति। सिन्धुजलसन्धिः अन्यायिनी आसीत् इति देशस्य जनाः अधुना अवागच्छन् इति प्रधानमन्त्री उल्लिखितवान्। सः अवदत् यत् भारतम् इतोपि न्यूक्लियर इत्यस्य भयादोहनं न सहतीति। भारत ने तय कर लिया है कि न्यूक्लियर की धमकियों को अब हम सहने वाले नहीं हैं। न्यूक्लियर ब्लैकमेल लंबे अरसे से चलाया, अब ब्लैकमेल नहीं सहा जाएगा। आगे भी अगर दुश्मनों ने ये कोशिश जारी रखी, हमारी सेना तय करेगी। सेना की शर्तों पर, सेना जो समय निर्धारित करे उस समय पर अब हम अमल में ला करके रहने वाले हैं। शत्रूणां कस्यापि प्रयासस्य वैफल्याय शक्तियुतां सशस्त्र व्यवस्थां निर्मातुं भारतं मिशन सुदर्शन चक्रस्य आरम्भं करिष्यतीति प्रधानमन्त्री मोदी अवदत्। श्रीमोदी अवदत् यत् अग्रिमेषु 10 वर्षेषु एतत् राष्ट्रिय सुरक्षा कवचं विस्तारितं सुदृढम् आधुनिकीकृतञ्च भविष्यति। रक्षायाः, तन्त्रज्ञानस्य, ऊर्जायाः, अन्तरिक्षस्य विनिर्माणस्य च क्षेत्रेषु भारतस्य प्रगतिम् उद्धृत्य आत्मनिर्भरभारतं विकसितभारतस्य प्रमुखेषु आधारस्तम्भेषु अन्यतमम् इति प्रधानमन्त्री अधोरेखितवान्। सः ऑपरेशन सिन्दूर इत्यस्य प्रशंसां कुर्वन् उक्तवान् यत् अभियानमिदं भारतस्य रक्षा स्वावलम्बनस्य निदर्शनमस्तीति। एक राष्ट्र के लिए आत्मसम्मान की सबसे बड़ी कसौटी आज भी उसकी आत्मनिर्भरता है। विकसित भारत का आधार भी है आत्मनिर्भर भारत। आत्मनिर्भरता का नाता हमारे सामर्थ्य से जुड़ा हुआ, इसलिए हमारे सामर्थ्य को बचाए रखने, बनाए रखने और बढ़ाए रखने के लिए आत्मनिर्भर होना बहुत अनिवार्य है। श्री मोदी अवदत् यत् सः कृषकाणां, मत्स्यपालकानां च हितस्य रक्षणार्थं भित्तिः भूत्वा स्थितः भविष्यति। भारतं कदापि तेषां हितविषये आपोषणं न करिष्यतीति। श्री मोदी 1 लाख कोटि रूप्यकाणां प्रमुखवृत्तियोजनायाः आरम्भं कृतवान्। यस्यान्तर्गतं नवनियोजितयुवकाः प्रतिमासं 15,000 रूप्यकाणि प्राप्नुयुरिति।
सः अवदत् यत् आर्थिकवृद्धेः गतिं वर्धयितुं रक्तपित्तस्य निर्मूलनार्थं शासनस्य आधुनिकीकरणाय च 47,200 $10 लक्षकोटिमितायाः अर्थव्यवस्थायाः अपेक्षायै भारतं सज्जं भवेदिति। प्रधानमन्त्री अवदत् यत् अस्य वर्षस्यान्तं यावत् भारतं स्वदेशनिर्मितं सेमीकण्डक्टर चिप्स इत्यस्य प्रवर्तनमपि करिष्यतीति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। यदा भारतेन स्वस्य स्वातन्त्र्यदिनम् आचर्यते तदा विदेशेषु स्थिताः भारतीयदूतावासाः अपि विशेषोत्साहेन देशभक्तिभावनया च दिवसोऽयं समाचरन्तः सन्ति। सामाजिकप्रसारमाध्यमे भारते स्थितः अमेरिकीयदूतावासः स्वातन्त्र्यदिवसस्य शुभाशयाः इति लिखितवान्। अमेरिकादेशस्य विदेशसचिवः मार्को रूबियो इत्येषः भारतीयजनेभ्यः अभिनन्दनं शुभाशयाश्च प्रेषितवान्। टोक्यो नगरात् भारतीयदूतावासस्य ध्वजारोहणस्य समारोहस्य दृश्यानि आगतानि सन्ति। मालदीव्स देशे भारतीयप्रवासिनः हर घर तिरंगा इति अभियानेन सह संयुज्य स्वातन्त्र्यदिनम् आचरन्तः सन्ति। गुरुवासरे किश्तवाड़ जनपदस्य पद्दार उपविभागस्य दूरस्थपर्वतग्रामे प्रचण्डः मेघस्फोटः अभवत्, येन द्वौ CISF इत्यस्य कर्मिणौ अनेके मचैलमाता तीर्थयात्रिभिश्च सह न्यूनातिन्यूनं 45 जनाः मृताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य जम्मूकश्मीरस्य उपराज्यपालेन मनोज सिन्हया सह तथा मुख्यमन्त्री ओमर अब्दुल्ला इत्यनेन च सह जम्मूकश्मीरस्य किश्तवाड़ क्षेत्रे मेघस्फोटस्य जलप्लावनस्य च स्थितिविषये वार्तालापो विहितः। सामाजिकमाध्यमे श्रीमोदी अवदत् यत् अधिकारिणः प्रभावितानां साहाय्यं कर्तुं भूमौ कार्यं कुर्वन्तः सन्तीति। अमेरिकादेशस्य राष्ट्रपतिनः डोनाल्ड ट्रम्पस्य रशियादेशस्य राष्ट्रपतिना व्लादिमीर पुतिन इत्यनेन सह अद्य अलास्का राज्यस्य एन्कारेज नगरे स्थितस्य अमेरिकादेशस्य संयुक्तसैन्याश्रयस्य एल्मेण्डोर्फ रिचर्डसन इत्यत्र मेलनं भविष्यति। अस्मिन् वर्षे जनवरी मासे ट्रम्प इत्यस्य राष्ट्रपतिपदे पुनरागमनात् परम् एतत् तेषां प्रथमं मेलनं भविष्यति। शिखरसम्मेलनात् पूर्वं ट्रम्पः अवदत् यत् सः मन्यते यत् पुतिनः यूक्रेनदेशे युद्धं समापयितुं सज्जः अस्तीति। समग्रे राष्ट्रे स्वतन्त्रता दिवसः ध्वजारोहणैः पदसञ्चलनविशेषैः सांस्कृतिककार्यक्रमैश्च आचर्यते। जम्मूकश्मीरे मुख्यमन्त्री ओमर अब्दुल्ला इत्येषः श्रीनगरस्य बक्सी क्रीडाङ्गणे राष्ट्रध्वजारोहणं कृतवान्। 6 वर्षेषु प्रथमवारं निर्वाचितप्रतिनिधिः केन्द्रशासितप्रदेशे उत्सवानां नेतृत्वं कृतवान्। सः नागरिकान् अभिवादयत्। किश्तवाड़ मेघस्फोटस्य पीडितानां विषये दुःखं प्रकटितवान्। पीडितानां परिवाराणां कृते साहाय्यस्य प्रतिज्ञाञ्च सः कृतवान्। उपराज्यपालः मनोज सिन्हा राजभवने स्वातन्त्र्ययोद्धिभ्यः सुरक्षाकर्मचारिभ्यश्च श्रद्धाञ्जलिम् अर्पयन् उत्सवस्य नेतृत्वं कृतवान्। तमिलनाडुराज्ये मुख्यमन्त्री MK स्टालिन् चेन्नईनगरस्य सेण्ट् जॉर्ज दुर्गस्य उपरि ध्वजारोहणं कृतवान्। उत्सवे पारम्परिककलाप्रदर्शनानि, RPF इति बलस्य श्वानदलस्य प्रदर्शनानि, द्विचक्रिकाप्रदर्शनानि च आसन्। राज्यसर्वकारेण प्रमुखेषु मन्दिरेषु भोजोपहाराणाम् आयोजनमपि कृतमस्ति। तथा च समाजसेवायाः राष्ट्रविकासस्य च कृते पुरस्काराः अपि प्रदत्ताः। त्रिपुराराज्यस्य मुख्यमन्त्री माणिक साहावर्यः अगरतलानगरे सुरक्षासेनानां भूमिकायाः प्रशंसां कुर्वन् प्रधानमन्त्री मोदीवर्यस्य आत्मनिर्भर भारत उपक्रमस्य समर्थनं कर्तुम् आह्वयत्। अस्मिन् दिवसे व्यापकरूपेण सहभागिता अभवत्। छात्राः, नागरिकाश्च देशभक्तिसङ्गीतमध्ये ध्वजारोहणं कृतवन्तः। तेलंगानाराज्ये मुख्यमन्त्री रेवन्त रेड्डी इत्यनेन तेलंगाना राइजिंग 2047 इति दूरदृष्टिपत्रस्य योजना उद्घाटिता। सः कृष्णा गोदावरी नद्योः न्याय्यं जलं प्राप्तुं प्रयत्नान् कर्तुं प्रतिज्ञां कृतवान्। गृहनिर्माण कल्याणयोजनां प्रगतिं च निरूपितवान्। तथैव पुदुच्चेरी राज्यस्य मुख्यमन्त्री N रङ्गासामी वर्येण अपि उत्सवस्य समये 4 वर्षाणां सर्वकारीय उपलब्धीनां समीक्षा कृता। इति वार्ताः।